ॐ श्रीमद्भगवद्गीतायाः पाठारम्भः। ॐ अखण्डमण्डलाकारं व्याप्तजनं चराचरं तत्त्वदर्शितं जनं तस्मै श्रीगुरुवे नमः। ॐ नमो नारायण। ॐ शुक्लां वरदर विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायते सर्वविघ्नप्रशान्तये। नारायणं नमस्कृत्यं नर चैव नरोत्तमं देवी सरस्वती व्यास ततजयमुदीरते। व्यासं वसिष्ठनप्तारं सत्ये पौत्रं कर्मसं पराशरात्मजं वन्दे शुकतातपतपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमः। वै ब्रह्मविद्याय वसिष्ठाय नमो नमः। अचर्तुवर्धन ब्रह्मादिबाहुरूपण हरिः आलालोचन शम्भु भगवान् बादरायणः। ॐ नमो नारायणाय। जय भाई श्री विष्णु, जय।